धूपं वनस्पतिर्वेदिभ्यः नानागन्धे संयुतः आग्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। दुलोपेतं सुगन्धं च मनोहरं लक्ष्मीराष्ट्रयामि खेतयामासगन्धुतामति तन्मन्त्रे देवताभ्यो नमः इति धूपमाघ्रापयामि धूपमाघ्रापयामि। साध्यं द्रवत्य संयुक्तं महिना योजितं प्रियं। गृहाणमङ्गलं देवं त्रैलोक्यविरामः भक्त्या देवं प्रयच्छामि देवाय परमात्मने त्राहि मानकातो राजभ्य ज्योतिर्नमोऽस्तु ते। धन्वन्तरिदेवताभ्यो नमः। साक्षात् स्थापय प्रत्यक्षदीपं दर्शयामि। धूपदीपा अनन्तरं शुद्ध आचमनीयं समर्पयामि। नैवेद्यं ददाति। ఓం ప్రోక్షాపురసంచ పుండరీకాక్ష పుండరీకాక్ష పుండరీకాక్షాయ నమః। ఓం ధన్వంతరి దేవతాభ్య నమః। తిరస్కారసమये నారికేలాन् నివేదయామి। అమృతమస్తు అమృతపస్త్రనమసి। ఓం ప్రాణాత్మనే నమః। ఓం ప్రాణాయ స్వాహ, ఓం అపానాయ స్వాహ, ఓం యానాయ స్వాహ, ఓం ఉదానాయ స్వాహ, ఓం సమానాయ స్వాహ। మధ్య మధ్య स्वाहा मध्ये मध्ये उदकपानीयं समर्पयामि। हस्तोपयामि हस्तप्रक्षालनं मुखे शुद्ध आचमनीयं समर्पयामि। मनोन्मनाय नमः। ताम्बूलार्धे अक्षितान् समर्पयामि। उभये नागवलितले ऋतमुत्तानं समायुक्तं ताम्बूलं प्रतिगृह्यतां। ताम्बूलं समर्पयामि। हिरण्यपात्रं वदो पूर्णं जुहाति मदभ्यो सानेति। एकदा ब्रह्मणमुपहरति एकदेव यजमान आयुस्तेजो दधाति। साम्राज्यं भोजो स्वराज्यं वैराज्यं पारमेष्ठितं राज्यं महाराजमाधिपत्य वयं श्रियकान्ताय कल्याणदये निदयेति नाम। श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। मङ्गलं कौसलेन्द्राय महनीय गुणात्मने चक्रवर्ति तनूजाय सार्वभौमाय मङ्गलम्। आनन्दमङ्गकर्पूर नीराजनं दर्शयामि। नीराजन अनन्तरं शुद्ध आचमनीयं समर्पयामि। नमस्कुर्वन्ति वृक्षान् धारयामि। हर नमः पार्वतीपते। హర హర మహాదేవ హర। ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద। ధన్వంతరిదేవతాభ్యో నమః। ఓం ధాతా పురస్తాద్యముదా జహార జహ్రః ప్రవిద్వాం ప్రతిశతస్రः తమేవ విద్వాన్ నమృతైః భవతి నాన్యः పంథా అయనాయ విద్యతే। రాజాధిరాజాయ ప్రసహ్య సాహినే నమో వయం why శ్రవణాయ కుర్మహే సమే కామాన్ కామకామాయ మహ్యం కామేశ్వరో why శ్రవణో దదాతు। కుబేరాయ why శ్రవణాయ మహారాజాయ నమః। ఓం తద్బ్రహ్మ ఓం తద్వాయుః ఓం తదాత్మా ఓం తత్సత్యం ఓం తత్సర్వం ఓం తత్పురో నమః। అంతశ్చరితభూతేషు గుహాయాం విశ్వమూర్తిషు త్వం యజ్ఞస్త్వం వషట్కారస్త్వమింద్రస్త్వం రుద్రస్త్వం విష్ణుస్త్వం బ్రహ్మత్వం ప్రజాపతిः। ఓం తదా ఆపో జ్యోతిరసోమృతం బ్రహ్మ భూర్భువస్సువరో నారాయణాయ విద్మహే వాసుదేవాయ ధీమహి తన్నో విష్ణుః ప్రచోదయాతు। మహాదేవ్యై విద్మహే విష్ణుపత్న్యై ధీమహి తన్నో లక్ష్మీः ప్రచోదయాతు। సుదర్శనాయ విద్మహే మహాజ్వాలాయ ధీమహి తన్నశ్చక్రः ప్రచోదయాతు। యో వేదాదోస్వర ప్రోక్తో వేదాంతేజ ప్రతిష్ఠితः తస్య ప్రకృతలీలస్య యः పరస్య మహేశ్వరः। ధర్మదేవతాభ్యో నమః। తమ పాదారవిందయోః వేదోక్త సువర్ణ మంత్రపుష్పాక్షతాన్ సమర్పయామి। యాని కాని చ పాపాని జన్మాంతరకృతాని చ తాని తాని ప్రదక్షిణంతే ప్రదక్షిణం పదే పదే। పాపోహం పాపకర్మాహం పాపాత్మా పాపసంభవः త్రాహి మాన్ కృపయా దేవ శరణాగతవత్సల అన్యథా శరణం నాస్తి త్వమేవ శరణం మమ తస్మాత్ కారుణ్యభావేన రక్ష రక్ష। జనార్దన ధ్యాతవత్స నమస్కారార్థం। సమర్పయామి. पुनः पूजां च करिष्ये। चन्द्रमाच्छादयामि, चामराब्जं विजामि, नृत्यं दस्यामि, गीतं श्रावयामि, आन्दोलिकानारयामि, वाद्यं घोषयामि, समस्त राजोपचार, देवोपचार, भक्तोपचार, शक्तोपचार, यन्त्रोपचार, तन्त्रोपचार पूजां समर्पयामि। यस्य स्मृत्यात् नामोक्त्यतः पूजां क्रियासु न्यूनं सम्बोधज्य मन्त्रं मन्त्रहीनं क्रियाहीनं भक्तिहीनं जनार्दन यत्पूजितं मया देव परिपूर्णं दस्ते। अनेन धनवन्त देवता ध्यान आवाहनादि षोडश उपचार पूजा भगवान् सर्वात्मक सर्वांश धन्वन्त देवता सुप्रीता सुप्रसन्ना वरदा भवतु। यत्फलं परमेश्वरार्पणमस्तु। अपराधसहस्राणि क्रियन्ते अहर्निशं मया दासो त्वमस्तु क्षमस्व। अपराध नमस्कारं समर्पयामि। संविधान भव।